यातो याताः सवे हासेतातो नो अभयं कुरुषन्नाः कुरुपरायाभ्यो भयन्नाः पाशुभियाः सान्दर्भवतो श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः बाडे हिरण्यगर्भाभ्यां नमः तजे पुरन्दराभ्यां नमः माता विजगमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः तान् देवताभ्यो नमः वासुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः सर्वेभ्यो सर्वतीर्थेभ्यो नमः सिद्धबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः मंगलमूर्तये नमः संकल्पः हस्ते अक्षतपुष्पाणि द्रव्याणि चादाय संकल्पं कुर्यात् ओम विष्णवे नमः ओम विष्णुर्विष्णुर्विष्णुः श्रीभगवतो महापुरुषस्य विष्णुराज्ञः प्रवर्तमानस्य अदसि ब्राह्मण प्रार्थे विष्णुपदे श्री श्वेतवाराहि जलवे भूरलोके जम्बुद्वीपे भारतवर्षे वदखण्डे आर्यावर्तैकदेशान्तर्गत अभिमुक्तवाणक्षेत्रे आनन्दवरे महास्थाने गौरीमुखे कण्टकविराहिते भागीरथ्याः पश्चिमे विक्रमस्ते बोद्धावतारे कालयुक्तसिद्धार्थनामने संवत्सरे श्रीसूर्योत्तरायणे शरदो महामाङ्गलमासोत्तमे मासे पुण्यमित्तमासे फाल्गुनमासे शुभे कृष्णपक्षे अद्य अष्टम्यां महापुण्यतो वास्रोवास्रः शनिवासरामृताय शुभनक्षत्रे गोत्रः अपना अपना गोत्र का नाम ले लेंगे अपना अपना नाम ले लेंगे सपत्नी गोह